अथ द्वितीयोऽध्यायः। इति सम्प्रश्नसम्पृष्टो विप्राणां रौमहर्षणिः प्रतिपूज्य वचस्तेषां प्रवक्तुमुपचक्रमे। सूत उवाच यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातर आजुहाव। पुत्रेति तन्मयतया तरवोऽपि नेतुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेकम् अध्यात्मदीपमतितितिर्षतां तमोन्धं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुम् उपयामि गुरुं मुनीनां। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो ग्रन्थमुदीरये। मुनयः साधुपृष्टोऽहं भवद्भिर्लोकमङ्गलं यत्कृतकृष्णसम्प्रश्नो येनात्माशु प्रसीदति। स वै पुंसां परो धर्मो यतो भक्तिरधोक्षजे अहैतुक्यव्यवहिता ययात्माशु प्रसीदति। वासुदेवे भगवति भक्तियोगः प्रयोजितः जनयत्याशु वैराग्यं ज्ञानं च यदहैतुकम्। धर्मस्वनुष्ठितः पुंसां विश्वक्सेन कथाश्रयां नोत्पादयेत्यतिरतिं श्रमयेव हि केवलम्। धर्मस्य ह्यापवर्ग्यस्य नार्थोऽर्थायेह कल्पते नार्थस्य धर्मैकान्तस्य कामो लाभाय हि स्मृतः। कामस्य नेन्द्रियप्रीतिर्लाभो जीवति यावता जीवस्यातत्त्वजिज्ञासोर्नार्थो यश्चेह कर्मभिः। वदन्ति तत्तत्त्वविदस्तत्त्वं यज्ज्ञानमद्वयं ब्रह्मेति परमात्मेति भगवानिति शब्द्यते। सत्तामात्रं तु यत्किञ्चित् सदसच्चाविशेषणम् उभाभ्यां भाष्यते साक्षात् भगवान् केवलस्मृतः। तच्छ्रद्दधाना मुनयो ज्ञानवैराग्ययुक्तया पश्यन्त्यात्मनि चात्मानं भक्त्या श्रुतिगृहीतया। अतः पुंभिर्द्विजश्रेष्ठा वर्णाश्रमविभागशः स्वनुष्ठितस्य धर्मस्य संसिद्धिर्हरितोषणम्। तस्मादेकेन मनसा भगवान् सात्वतां पतिः श्रोतव्यः कीर्तितव्यश्च ध्येयः पूज्यश्च नित्यदा। यदनुध्यायिनो युक्ताः कर्मग्रन्थिनिबन्धनं छिन्दन्ति कोविदास्तस्य को न कुर्यात् कथारतिम्। शुश्रूषो श्रद्दधानस्य वासुदेवकथारतिः स्यान्महत्सेवया विप्राः पुण्यतीर्थनिषेवणात्। शृण्वतां स्वकथां कृष्णः पुण्यश्रवणकीर्तनः हृद्यन्तस्थो ह्यभद्राणि विधुनोति सुहृत्सताम्। नष्टप्रायेष्वभद्रेषु नित्यं भागवतसेवया भगवत्युत्तमश्लोके भक्तिर्भवति नैष्ठिकी। तदा रजस्तमो भावाः कामलोभादयश्च ये चेतजेतैरनाविद्धं स्थितं सत्त्वे प्रसीदति। एवं प्रसन्नमनसो भगवद्भक्तियोगतः भगवत्तत्त्वविज्ञानं मुक्तसङ्गस्य जायते। भिद्यते हृदयग्रन्थिः छिद्यन्ते सर्वसंशयाः क्षीयन्ते चास्य कर्माणि दृष्टे येवात्मनीश्वरे। अतो वै कवयो नित्यं भक्तिं परमया मुदा वासुदेवे भगवति कुर्वन्त्यात्मप्रसादनीं। सत्त्वं रजस्तमजिति प्रकृतेर्गुणास्तैः युक्तः परपुरुष एक इहास्य धत्ते। स्थित्यादये हरिविरिञ्च हरेति संज्ञाः श्रेयांसि तत्र खलु सत्त्वतनो नृणां स्युः। पार्थिवाद्दारुणो धूमः तस्मादग्निस्त्रयीमयः तमसस्तु रजस्तस्मात् सत्त्वं यद्ब्रह्मदर्शनम्। भेजिरे मुनयोथाग्रे भगवन्तमधोक्षजम् सत्त्वं विशुद्धं क्षेमाय कल्पते नेतराविह। मुमुक्षवो घोरमूढान् हित्वा भूतपतीनथ
नारायणकलाः शान्ता भजन्ति ह्यनसूयवः रजस्तमः प्रकृतयः समशीलान् भजन्ति वै पितृभूतप्रजेशादीन् प्रियैश्वर्यप्रजेप्सवः वासुदेवपरा वेदा वासुदेवपरा मखाः वासुदेवपरा योगा वासुदेवपराः क्रियाः वासुदेवपरं ज्ञानं वासुदेवपरं तपः वासुदेवपरो धर्मो वासुदेवपरा गतिः स ये वेदं ससर्जाग्रे भगवानात्ममायया सदसद्रूपया चासौ गुणमय्या गुणो विभुः तया विलसितेष्वेव गुणेषु गुणवानिव अन्तः प्रविष्ट आभाति विज्ञानेन विजृम्भितः यथा व्यवहितो वह्निर्दारुष्वेकस्वयोनिषु नानेव भाति विश्वात्मा भूतेषु च तथा पुमान् असौ गुणमयैर्भावैर्भूतसूक्ष्मेन्द्रियादिभिः स्वनिर्मितेषु निर्विष्टो भुङ्क्ते भूतेषु तद्गुणान् भावयन्नेष सत्त्वेन लोकान् वै लोकभावनः लीलावतारानुगतः तिर्यङ्नरसुरादिषु इति श्रीमद्भागवते महापुराणे पारमहंस्याम् अष्टादशसाहस्र्यां संहितायां प्रथमस्कन्धे नैमिषीयोपाख्याने द्वितीयोऽध्यायः समाप्तः। श्रीमध्वेशार्पणमस्तु।